नमो नमो विरूपेभ्यो विश्वरूपेभ्य साम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तयेषाम् किञ्चनाममत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषिदष्टमशिवतमशिवो नः सुवना भवा परमे वृक्ष आयुधम् निधाय कृत्यम् वसा